హరే కృష్ణ. 79వ దశకము వేణుగానము రెండవ రాగం. త్వత్వపూర్ణవకలాయ కోమలం ప్రేమదోహనమశేషమోహనం బ్రహ్మతత్వపరచిన్ముదాత్మకం వీక్ష్య సమ్ముముహురన్వహం శ్రియః. కృష్ణ మన్మథోన్మథితమానసాః క్రమాత్ त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे. कृष्ण निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे. कृष्ण काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम्. कृष्ण मारबाणधुतखेचरीं कुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम्. कृष्ण वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः. कृष्ण निर्विशङ्कभवदङ्गदर्शिनीः खेचरीः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नन्वमानयन्. कृष्ण आपिभेयमधरामृतं कदा वेणुभुक्तरसशेषमेकधा दूरतो बत कृतं दुराशयैः याकुला मुहुरिमाः समामुहन्. कृष्ण प्रत्यहं च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्यमूढताम्. कृष्ण रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्नतस्यान्न वा स्यात् तासान्त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश. కృష్ణ వేణుగానమును 79వ దశకం సమాప్తము. శ్రీ హరయే నమః. హరే కృష్ణ.